ॐ हरिश्री गणपतये नमः। अविघ्नमस्तु। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णपरमात्मने नमः। ॐ श्रीगुरुभ्यो नमः। ശ്രീമന്നാരായണീയം ദശകം 3 ഭക്തിപ്രാർത്ഥന. पठन्तो नामानि प्रमदभरसिन्धौ निपतिताः स्मरन्तो रूपं ते वरद कथयन्तो गुणकथाः चरन्तो ये भक्तास्त्वयि खलु रमन्ते परममून्। अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान्। गदक्लिष्टं कष्टं तव चरणसेवारसपरेऽपि अनासक्तं चित्तं भवति बद विष्णो कुरु दयां। भवत्पादाम्भोजस्मरणरसिको नाम निवहान् अहं गायं गायं कुहचन विवत्स्यामि विजने। कृपा ते जादा चेत् किमिव न हि लभ्यं तनुभृतां। मदीयक्लेशौखप्रशमनदशा नाम कियती न के लोकेऽस्मिन् अनिशमयि शोकाभिरहिता। भवद्भक्ता मुक्ता सुखगतिमसक्ता विदधते। मुनिप्रौढारूढा जगति खलु गूढात्मगतयो भवत्पादाम्भोजस्मरणविरुजो नारदमुखाः। चरन्दीश स्वैरं सतत तत्परिनिर्बाधपरचेत् सदानन्दाद्वैत प्रसरपरिमग्ना किमपरम्। भवद्भक्तिस्फीता भवतु मम सैव प्रशमयेत् अशेषक्लेशौखं न खलु हृदि सन्देहकणिका। न चेद्व्यासस्योक्ति स्तव च वचनं नैकमवचो भवेत् मिथ्यारथ्या पुरुषवचनप्रायमखिलम्। भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेत् अखिलपरितापप्रशमनी। पुनश्चान्दे स्वान्दे विमलपरिबोधोदयमिळत् महानन्दाद्वैतं दिशति किमतः प्रार्थ्यमपरम्। विधूय क्लेशान्मे कुरु चरणयुग्मं धृतरसं भवल्क्षेत्रप्राप्तौ करमपि च ते पूजनविधौ। भवन्मूर्त्यालोके नयनम् अथ ते पादतुलसी परिघ्राणे घ्राणं श्रवणमपि ते चारुचरिते। प्रबुधाधिव्याधिप्रसवचलिते मामगहृदि त्वदीयं तद्रूपं परमरसचिद्रूपमुदीयात्। उदञ्जद्रोमाञ्जो गलितबहुहर्षाश्रुनिवहो यथा विस्मर्यासं दुरुपशमपीडापरिभवान्। मरुद्गेहाधीश त्वयि खलु पराञ्जोऽपि सुखिनो भवत्स्नेही सोऽहं सुबहुपरितप्ये च किमिदम्। अकीर्तिस्ते मा भूत् वरद गदभारं प्रशमयन् भवद्भक्तोत्तंसं झटिति कुरु मां कंसदमन। किमुक्तैर्भूयोभिस्तव हि करुणा यावदुदीयात् अहं तावद्देव प्रहितविविधार्थप्रलपितः पुरक्लृप्ते पादे वरद तव नेष्यामि दिवसान्। यथाशक्तिव्यक्तं नतिनुति निषेवा विरजयन्। सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द। सर्वं गुरुपवनपुरेश्वरार्पणमस्तु।